अनाश्रित कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निण चाक्रिय। यं सन्न्यासमिति प्राहुर्योगं त्वं विद्धि पाण्डव। न हंस्यन्नस्तसङ्कल्पो योगी भवति कश्चन। आरुरुक्षो मुनिर्योगं कर्म कारणमुच्यते। योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हीनेन्द्रियार्थेषु न कर्मस्वनुषज्यते। सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते। उद्भरेद्वात्मनात्मानं नात्मानमवसादयेत् आत्मैव या।